श्रीगुरुभ्यो नमः। हरिः ओम्। पीवो नागोरगिवृधः सुमेधाः श्वेतस्य शक्तिनिगितामभिश्रीः ते वायवे समनसोऽभितस्थुः विश्वे नरस्वपद्यानि चक्रुः रायेण यञ्जज्ञतो रोदसी उभे राये देवी धिषनाथादिदेवम् अथा वायुर्नियुतः षष्ठत स्वाहा उत श्वेतं वसुधितिर्निरेगे आवायो प्रयाभिः प्रवायुमच्छा बृहती मनीषा बृहद्रयिं विश्ववारागोरथप्रा द्युदद्यामानियुतः पद्यमानः कविः कविमियक्षसि प्रयज्यो आनो नियुद्भिः शतिनीभिरध्वरम् सहस्रिणीभिरुपयाहि यज्ञम् वायो अस्मिन् हविषि मादयस्व यूयं पाद स्वस्तिभिः सदा नः प्रजापतेन त्वदेतान्यन्यः विश्वा जातानि परिदा बभूव यत्कामास्ते जुहमस्तन्नो हस्तो भयज्ञस्यामपदयो रहीनां पतीयजतं बृहन्तम् अस्मिन् भरे नृतमं वाजसासौ प्रजापतिं प्रथमजामृतस्य यजामदेवमधिनो ब्रवीतो प्रजापते त्वन्निधिपाः पुराणः देवानां पिता जनिता प्रजानां पतिर्विश्वस्य जगतः परस्वाहा हविर्नो देव विहवे जुषस्व तवे मे लोकाः प्रदिशो दिशश्च परावतो निवद उद्वतश्च प्रजापते विश्वसिर्जीवधन्य इदन्नो देव प्रतिहर्य हव्यम् प्रजापतिं प्रथमै यज्ञियानां देवानामग्रे यजतै यजध्वम् स नो ददातु द्रविणगुं सुवीर्यम् रायस्पोषं विश्यतु नाभिमस्मे यो राय ईशे सददाय मुख्यः यः पशूनागो रक्षिताविष्ठितानां प्रजापतिः प्रथमजारदस्य ओ